व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटितरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीश। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति पटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सर्वे सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः। समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। पूर्वदिने तत्र अलोनन्तराः संयोगाः इति सूत्रव्याख्यान प्रसंगे तत्र भाष्यकारः एकं प्रश्नं उत्थापितवान्। अथ यत्र बहूनाम् आनन्तर्यं किं तत्र द्वयोः संज्ञा भवति आश्रित अविशेषेण कश्चात्र विशेषः इति विषये वार्तिककारस्य वार्तिकं भवति समुदाय संयोगादिलोको मश्चेत्। तो अत्र यद्यपि केवलं मत्स्य इति उपस्थापितं किन्तु भाष्यकारः अनेकान् प्रयोगान् तत्र उपन्यस्तवान्। समुदाय संयोगादिलोपो मत्स्यैर्न सिद्ध्यति मंक्ता मंक्तुम् इह च निर्ग्लेयात् निर्ग्लायात् निर्म्लेयात् निर्म्लायात् वान्यस्य संयोगादि इत्यत्वं न प्राप्नोति। इह च संस्वरिशिष्ट ऋतसंयोगा इति इड न प्राप्नोति। इह च संस्वर्यते इति गुणोर्ति संयोगाद्योः इति गुणो न प्राप्नोति। इह च गोमान करोति यौमान करोति संयोगान्तस्य इति संयोगान्तस्य लोपः इति लोपो न प्राप्नोति। इह च निर्ग्लानः इति संयोगादेरातो धातुर्यण्वतः इति निष्ठानत्वं न प्राप्नोति। एवं भूताः अत्र अनेके प्रयोगाः उपन्यस्ताः। यद्यपि एतस्य सामान्य रूपेण व्याख्यानं जातं तथापि किञ्चित् विचारणीयः विषयः वर्तते। यत् अत्र समुदाय संयोगादिलोपे सति तत्र कथं मस्जेर् तत्र संयोगादिरूपः न सिद्ध्यति मंक्ता मंक्तुम् इत्यत्र रथास्को संयोगादिरन्ते च इत्यनेन सकारस्य लोपः भवति। अत्र मत्स्य धातुः भवति। मत्स्य धातोः अत्र त्रिच् प्रत्ययः मंक्ता इत्यत्र मंक्त इत्यत्र तुमुन् प्रत्ययः मत्स्य त्रिच् मत्स्य तत्र तत्र तुमुन् प्रत्ययः वर्तते। मत्स्य त्रिच् मत्स्य तुम् इत्यवस्थायाम् अत्र एकं सूत्रं भवति मत्स्य नशोर्झल्। मत्स्य नशोर्झल् इति सूत्रेण अत्र नुमागमः भवति। अन्त्याचः परः मकार घटकः यकार तस्मात् परः नुम विधीयते। मन्स् ज त्रि मन्स् ज तुम इति भवति। अत्र जकारस्य चोकु इति नुकुत्वे नकारस्य अनुस्वारे परसवर्णे चक्रते सति मंज मंग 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 तत्र खर्च इति चर्पमपि स्यात्। तो मंक त्रि मंक तु इति भवति। अत्र सकारस्य संयोगा तत्र स्को संयोगादरन्ते च सूत्रेण लोपः जायते। तेन मंक्ता स्वाधिकारी सति मंक्ता मंक्तु रूपं सिद्ध्यते। अत्र यदा अनेकेषाम् अर्थात् बहूनां संयोग संज्ञा भवति तर्हि तत्र नकार सकार ककार तकार एते वर्णाः एवं भूताः सन्ति। यत्र अत्र अचः आन्तर्यं नास्ति तस्मात् धेतोः
अत्र एतेषां संयोग संज्ञा भवति सर्वेषां। तो संयोगादित्वेन तस्य अभावात् अत्र यतोहि अत्र संयोगः तत्र संयोगादि तत्र नकारः भवति न तत्र सकारः अस्मात् हेतु तस्य लोपः न स्यात्। अथवा मस्य इत्यवस्थायामेव चेत् लोपः क्रियते तर्हि संयोगः भवति ज इति। ज अत्र संयोग संज्ञा तस्य भवति तस्याम् अवस्थायां यतोहि अत्र न स ज एतेषां समेषां तत्र संयोग संज्ञा भवति निमुच्यते सति। सकारस्य तत्र सजयोः तत्र संयोग संज्ञा न भविष्यति, अतः सकारः तत्र आदिरेव न भवति। उसको संयोगदरन्ते च इति सूत्रस्य प्रवृत्तिरेव न स्यात्, अस्मात् धेतोः बहूनां संयोग संज्ञा न करणीया इति सिद्ध्यते। एवं निर्ग्लेयात् निर्म्लायात् अत्रापि संयोग संज्ञा अत्र निर्ग्ल इति समुदायस्य भविष्यति। फलतः अत्र वान्य संयोगादि इत्यत्रापि इत्थं न प्राप्नोति। कारणं तस्य इत्थं वर्तते यत् वान्यस्य संयोगादेः इति यत् सूत्रमस्ति तस्य कः अर्थः पूर्वं विचारणीयः। तत्र वान्य संयोगादि इति सूत्रस्य अर्थः भवति भूमास्थादेरन्नस्य संयोगादेर धातोः आतः एत्वं स्यात् अर्धातुके किति लिंग एवं तत्र वर्तते। यद्यपि तत्र लिंग लकार स्वयं प्रयोगः वर्तते एव संयोग संज्ञा भवति तत्र रेफम आदाय निर्ग्लायात् निर्म्लायात् इत्यत्र। यदा रेफम आदाय भवति तदा अत्र संयोगादि धातुरेव नास्ति। यतोहि अत्र रेफम आदाय संयोग संज्ञा भवति। यदा संयोग संज्ञा रेफम आदाय भवति तर्हि धातु संयोगादिर्न भवति। तो संयोगादित्वाभावात् तद् घटकस्य आकारस्य एत्वमपि विकल्पेन न स्यात् एवं अत्र तात्पर्यम्। एवं संस्वरिशिष्ट इत्यत्रापि तथैव बोध्यम्। अत्र सूत्रं भवति ऋतश्च संयोगादे। ऋतस्य संयोगादे इति सूत्रस्य अर्थस्तावत् भवति अत्र ऋतश्च संयोगादेः एतस्य अर्थः भवति ऋतस्य संयोगादेर्गुणः इति सूत्रं ऋदन्तस्य संयोगादेः अङ्गस्य गुणः स्यात् लिटि इति सूत्रं वर्तते। प्रयोगः अत्र दत्तः वर्तते संस्वरिशिष्ट संपूर्वक तत्र श्री धातुः वर्तते। अत्र तत्र स्युडागमः तस्य इडागमः भवति गुणः भवति स्वरिशीष त इति भवति। अत्र तत्र शुटः सकारषष्ठे तकारषष्ठे स्वरिशिष्ट इति सम इति उपसर्गे सति संस्वरिशिष्ट भवति। एतत् सूत्रस्य अर्थः वर्तते ऋदन्तस्य संयोगादेः गुणः स्यात् लिटि अर्थात् ऋदन्तस्य धातोः। तो ऋदन्तस्य संयोगादेः धातोः अङ्गस्य इति कथनेन तत्र धातुरेव ग्रहणं भवति तस्य गुणः स्यात् लिटि परे। अत्र लिट् नकारः वर्तते किन्तु यः धातुः वर्तते अङ्गः वर्तते अङ्गं वर्तते तद् अङ्गं तत्र संयोगादि नास्ति। कथं संयोगादिः नास्ति? यतोहि संस्वरशिष्ट्यत्र मकारम् आदाय मकार सकार वकार सकार वकाराणाम् एतेषां संयोग संज्ञा भविष्यति। तर्हि यदङ्गं वर्तते स्वर इति तत् संयोगादिरेव नास्ति। अतः अत्र संयोगितः संयोगादिर्गुणः इति सूत्रेण
अत्र गुणः न स्यात् ऋतसंयोगादि इति ईडेन पर अत्र ईडागमस्य तत्र तात्पर्यं यतोहि अत्र सूत्रद्वयं वर्तते ऋतसंयोगादिर्गुणे ऋतसंयोगादि इति अपरं सूत्रं वर्तते तत्सूत्रं कथयामि यतोहि अत्र भ्रमः मयि अपि जातः कथयामि तावत् तत्सूत्रमस्ति ऋतसंयोगादि इति भिन्नं सूत्रं वर्तते तत्सूत्रं तत्र कथयति क्षम्यताम् तत्र ऋतसंयोग ऋदन्ता संयोगादेः परयो लिंग सिचो ऋड्वा स्यात्तङ् इति सूत्रार्थः ऋदन्ता संयोगादेः लिंग सिचोः परयो तो ऋदन्ता संयोगादेः धातोः परयोर लिंग सिचो ऋड्वा स्यात्तङ् इति सूत्रार्थः वर्तते अत्र अयं धातुः यः भवति स संयोगादि न भवति अस्मात् हेतु अत्रापि ईडागमः न स्यात् इति तत्र एवमेव संस्वर्यते इत्यर्थ गुणोऽपि संयोगाद्योः इत्यत्रापि तथैव अत्र संपूर्वक स्त्री धातुः वर्तते अत्र गुणोऽपि संयोगादि इत्यनेन गुणः भवति किन्तु अयं धातुः संयोगादि न भवति कथं तत् अत्रापि मकार सकार वकाराणामेव संयोग संज्ञा जायते अतएव तत्र संयोगादि न भवेत् फलतः गुणोत् संयोगादि गुणः न भविष्यति गोमान करोति यौमान करोति इत्रापि संयोगान्तस्य लोपे सूत्रस्य प्राप्तिर्न भवति यतोहि यत्र नकार मकार इति समुदायमादाय यत्र संयोग संज्ञा विधीयते तत्र संयोगान्तत्वं नकारे नास्ति अतः नकारस्य लोपस्य प्राप्तिरेव नास्ति एवं निर्ग्लानः निर्म्लानः अत्रापि तो संयोगादेः धातोर्यणवतः इस सूत्र निष्ठा नकारस्य न स्यात् कथम अत्र रेफम आदाय र ग ल इति समुदाय संयोग संज्ञा भविष्यति अत्रापि धातु संयोगादि न भवति एवं एते दोषाः अत्र दत्ताः सन्ति तत्र कश्चन विचारः भवति कः विचारः यतोहि एते सर्वेपि दोषाः ये भवन्ति तत्र कारणं वर्तते पूर्वं धातुः साधनेन युज्यते पश्चात् उपसर्गेण अथवा पूर्वं धातुः तत्र उपसर्गेण युज्यते पश्चात् साधनेन अत्र कः पक्षः वर्तते एतस्मिन् विषये विचारणीयः यद्यपि मंक्ता मंक्तुम् इति विषये तत्र अयं विचारः न भवितुमर्हति किन्तु निर्ग्लेया संस्वरिशिष्ट निर्ग्लानः इत्यत्र तादृशः विचारः भवितुमर्हति तो अत्र पूर्वं धातु साधनेन युज्यते यदा अयं पक्षः स्वीक्रियते तर्हि निर्ग्लेयात् संस्वरिशिष्ट संस्वर्यते निर्ग्लानः इत्यत्र दोषः नास्ति तत्र सूत्राणां प्रवृत्तिः स्यादेव किन्तु यदा अयं पक्षः स्वीक्रियते पूर्वं धातुः उपसर्गेण युज्यते पश्चात् साधनेन तथा एते दोषाः स्युरेव एवं पक्षः अपि च अत्र कः पक्षः एकः पक्षः भवति वाक्यसंस्कारपक्षः अपरः भवति तत्र पदसंस्कारपक्षः अत्र विशेषरूपेण तत्र गोमान करोति इत्यत्र यदा पदसंस्कारपक्षः स्वीक्रियते तत्र अयं दोषः न आगच्छति यतोहि अत्र नकारः संयोगान्त तत्र नकारे संयोगत्वम् अस्त्येव नहि अतः अत्र संयोगान्तस्य लोपे सूत्रस्य प्रवृत्तिरेव भवति अतः कश्चन दोषः अत्र न जायते एवं रूपेण तत्र व्यवहारः भवति फलतः अत्र गोमान करोति यौमान करोति इत्यत्र यदा अस्माभिः वाक्यसंस्कारपक्षः स्वीक्रियते तदा अयं दोषः एवमेव निर्ग्लेयात् निर्म्लेयात् इत्यादिषु अत्रापि यदा तत्र पूर्वं धातुः सर्गेण पश्चात् साधने अयं पक्षः स्वीक्रियते तदा एते दोषाः भवितुमर्हन्ति एवं रूपेण तत्र विचारः फलतः अत्र भाष्ये पूर्वं धातुः सर्गेण युज्यते पश्चात् साधनेन इति पक्षमादाय अथ च गोमान करोति इत्यादिषु तत्र पूर्वं तत्र वाक्यसंस्कारपक्षाश्रयेण एतेषां दोषाणां कथनं वर्तते अन्यथा तत्र दोषाः न भवन्ति किन्तु मत्स्य इत्यत्र दोषः भवति तथा स्वीकारे अतएव समुदाय संयोगाद्योर्मस्येः इति कथनं
तत्र वार्तिककारस्य विद्यते। अनया तत्र जिज्ञासया यत् प्रतिपादितं भगवता भाष्यकारेण तत् सर्वं मनसि भवतु नाम। यद्यपि एते दोषाः तथा न भवितुमर्हन्ति। कथं तत्र एकतर पक्षेण लक्ष्य सिद्धौ पक्षान्तरेण दोषदानम् अनुचित कृत्वा अत्र पूर्वं धातुः साधने नियुज्यते इति पक्षमादाय भात्पदसंस्कार पक्षं चादाय अन्ये दोषाः न भवितुमर्हन्ति मस्य इत्यत्र दोषं विहाय। अतएव तद्दोषं दोषं मत्वैव अत्र भगवान् भाष्यकारः समाधानं ददाति। अस्तु तर्हि द्वयोः संयोगः अर्थात् द्वयोः हलोः संयोग संज्ञा भवति। यत्र भावः तत्र अजरहितः रहितः हल भवति तत्र अनेकेषु सत्स्वपि द्वयोरेव तत्र संज्ञा स्यात्। अनेन किं भवति यदा मस्य इत्यत्र म न स ज एतेषां तत्र स्वरूपं वर्तते। तो सज इति समुदायमादाय तत्संयोग संज्ञा भवति। फलतः अस्को संयोगाद्योरन्ते च इति सूत्रस्य प्रवृत्तौ सत्यां सकारस्य लोपे मंक्ता मंक्तिम् इति तत्र प्रयोगाणां सिद्धि भविष्यति। एवमेव तत्र ग्लेयात् ग्लायात् इत्यापि तत्र गल इति संयोगमादाय अत्र ईत्वमपि स्यात्। एवं संस्वरे श्रेष्ठ इत्यत्रापि तत्संयोगादि इति सूत्रेण अत्र इडागमः स्यात्। यतो हि श्री इति सकार वकारमादाय अत्र संयोग संज्ञा जायते। गोमान् करोति इत्यत्र तत्र सः दोषः नास्ति। यद्यपि अत्र गोमान् करोति इति नकार ककारमादाय तत्र वर्तते संयोग संज्ञा, तो संयोग संज्ञायाः तथा सत्यपि सत्यामपि तत्र दोषः नास्ति। यतो हि अत्र संयोगान्तस्य लोपसंयोगः तत्र न संयोगान्तत्वेन तत्र नकारः आगच्छत्येव न अतएव लोपस्य प्रवृत्तिर्न भवति। एवमेव तत्र निर्ग्लान निर्मलान इत्यत्रापि तत्र गल इति आदाय मल इति आदाय संयोगादे रातो धातुर्यणतः सूत्र निष्ठानकार सत्त्वं भवितुमर्हति। अतः एवं रीत्या अत्र दोषः न भवति। किन्तु भाष्यकारः कथयति चेत् द्वयोः हलोः संयोग संज्ञा भवति तर्हि द्विर्वचनत्वं न सिद्ध्यति। क्व न द्विर्वचनं सिद्ध्यति तत्प्रयोगं भाष्यकारः प्रदर्शयति। द्वयोः हलोः संयोग इति चेत् द्विर्वचनं न सिद्ध्यति। इन्द्रम् इच्छति इन्द्रियति इन्द्रियते सन् इन्दिद्रीईषति इति रूपं तत्र वर्तते। अत्र इन्द्रम् इच्छति इति विग्रहे अत्र क्यच् प्रत्ययकृते सति इन्द्रियति इति भवति। इन्द्रियति तत्र इन्द्रियतुम् इच्छति इति विग्रहे अत्र सन् प्रत्ययः क्रियते। इन्द्रिय स इति भवति। इडागमः भवति। यकार घटकस्य अतोलोपः इति सूत्रेण लोपे सति अत्र इन्द्रिईश इति जायते। अत्र द्वित्वं भवति संज्ञको इति सूत्रेण। तो कस्य द्वित्वं स्यात् अत्र द्वितीयस्य एकाचः अर्थात् इंद्र इति दकार घटकस्य तत्र दकारस्य अत्र भविष्यति। किन्तु अत्र दकारस्य न भवितुमर्हति। नन्द्रा संयोगदा हि दुर्वचनस्य निषेधः प्राप्नोति। यतो हि अत्र द्वयोः संज्ञा क्रियते। तो नकार दकारयोः तत्र स्वरूपम् आदाय अत्र संयोग संज्ञा भविष्यति। अतः अत्र नकार दकार रकारयोः संयोग संज्ञायाः सत्वात् अत्र नकार दकारः वर्तते। तयोः संज्ञा तत्र द्विर्वचनस्य निषेधः प्राप्नोति। फलतः अत्र इन्द्रिईषति इत्येव रूपं स्यात्। इन्दिद्रियशीति रूपं न भविष्यति। एवं रूपेण तत्र दोषः दत्तः वर्तते। तत्र कथयति यतो हि अत्र संयोगस्य या स्थितिः वर्तते अत्र त्रयः हलः सन्ति नकारः दकारः रकारः। अत्र संयोग संज्ञापि द्वयोः इति कृत्वा तत्र नदौ इति भवति दरौ च इति भवति। तो दकार संयोगादित्वात्
दरौ इत्यत्र दकारस्य दुर्वचनत्वेन सन्निषेधः भविष्यति इति कथनस्य आशयः। भाष्यकारः समादधाति तत्र कात्यायनपक्षतः नवाज् विधेः अर्थात् नवा एष दोषः। किं कारणम् अज् विधेः नदराः संयोगादयोः न दुरुच्यन्ते अजादेरिति तत्र अजादे इत्यस्य अनुवृत्तिः भवति। अयम् अजाश्रयः विधिः भवति। अजाश्रयः प्रतिषेधः विधिः। अजादि इत्यत्र कर्मधारयः अर्थात् अजादेः परः यः न दराः तेषां द्वित्वं न भवति। अत्र अजादिः भवति तत्र इकारः, तस्मात् परः तत्र नकारः वर्तते न तु दकारः। इन्द्र इत्यत्र दकारः अजादेः परः नास्ति। फलतः अत्र अजादि इत्यत्र कर्मधारः अच एव आदिः इति अजादिः अत्र कर्मधारः समासः इति प्रदीपकारः व्याख्यातवान्। अजादि इति कर्मधारः तेन अचः आदेः अर्थात् आदिभूतः यः अच् तस्मात् परः यः तत्र नदराः तेषां तत्र द्वित्वं न भवति। अत्र नकारः तु अचः परः वर्तते, आदेः अचः परः, किन्तु दकारः नास्ति। अतः दकारस्य तत्र अव्यवहितपरत्वाभावात्, यतोहि अत्र अजादेः इत्यत्र पंचमी विभक्ति, तस्मात् द्वितीयः इत्यस्य अत्र सम्बन्धः भविष्यति। तेन तत्र अजादेः अव्यवहितपरः पराः नदराः द्वित्वं न लभन्ते इति सूत्रार्थः भविष्यति। तेन अत्र नकारस्य व्यवधानात् दकारः अजादेः परः नास्ति, फलतः अत्र द्वित्वं सिद्ध्यति। एवं रूपेण अत्र कश्चन दोषः न जायते। पुनः अत्र आक्षेपः भवति अथ यद्येव बहूनां संयोगसंज्ञा अथापि द्वयोर्द्वयोः किं गतम् एतत् इयता सूत्रेण आवेशित अन्यतरस्मिन् पक्षे भूयः सूत्रं कर्तव्यम्। अत्र विचारः भवति यत् बहूनां संयोग संज्ञाया तत्र विहिता तत्र दोषाः दत्ताः, अथापि द्वयोः यदा संज्ञा भवति तथापि भवति। अत्र एवं विचारः स्वयमेव सिद्ध्यति। एतस्य सूत्रस्य हलोऽनन्तरः संयोग इति सूत्रस्य का आवश्यकता वर्तते? किं गतम् एतत् इयता सूत्रेण आहुषित अन्यतरस्मिन् पक्षे भूयः सूत्रं कर्तव्यम्। अर्थात् तत्र संयोग संज्ञा विधायकं किमपि अन्यत् सूत्रं स्यात्। उच्यते अत्र गतम् इत्याह। गतम् इत्याह अर्थात् अनेनैव सूत्रेण सर्वं समाधानं भवितुमर्हति। कथं? यदा तावत् बहूनां संयोग संज्ञा तदा एवं विग्रहः करिष्यते अविद्यमानम् अन्तरम् येषाम्। एवं भूतः यः समुदायः तस्य संयोग संज्ञा भवति। तत्र अन्तरं व्यवधानम् अविद्यमानं वर्तते। व्यवधानं तत्र विजातीयस्य भवति, न तु सजातीयस्य। अत्र हलां विजातीयः भवति अच्, अचां विजातीयः भवति हल्। अस्मात् हेतोः विद्यमानं तत्र अच् अन्तरं येषां ते तत्र अनन्तराः। तो हलोऽनन्तराः संयोग संज्ञा एवं रूपेण तत्र भवति। अतएव तत्र अज्भिरव्यवहिता हलः संयोग संज्ञासु इति वृत्तौ वर्तते। यदा द्वयोः तदा एवं विग्रहः करिष्यते अविद्यमाना अन्तरा येषाम्। एवं रूपेण व्याख्याने सति सर्वं भवति। द्वयोश्चैव अन्तरः कश्चित् विद्यते वा न वा, अत्र एवं विचारः भवति। द्वयोश्चैव अन्तरः तत्र यच्चेत् नास्ति तर्हि द्वयोः तत्र संयोग संज्ञा भवति। एवं रूपेण मध्ये यः आधेयः स द्वयोरेव मध्ये भवति इति संसर्गवत् द्विप्रयोगस्यापि विशेषावगाहि हेतुत्वात् बहुषु द्वयोः संज्ञा भविष्यति इति तात्पर्यं वर्तते। अत्र अर्थात् यत्र बहवः हलः सन्ति अज्भिः अव्यवहिताः तत्रापि द्वयोः एव संयोग संज्ञा भवति। तत्र त्रयाणां चतुर्णां वा
संयोग संज्ञा न भवति अनिश्चितं भवति। पुनः अत्र कश्चन आक्षिपति एमपि बहुनामेव प्राप्नोति यानि भवान् अत्र षष्ठ्या प्रतिनिर्दिशति एतेषाम् अन्येन व्यवाये न भवितव्यम्। अर्थात् यदा बहवः सन्ति तत्रापि संयोग संज्ञा तत्र बहुनां स्यात्। यद्यपि बहुनां कथनम् इति तत्र तथा नास्ति, किन्तु तथा अत्र येषाम् इति बहुवचन निर्देशः वर्तते, अतः बहुत्वस्य तत्र अविवक्षणात् अत्र द्वयोः न स्यात्। एवं तत्र कश्चन ब्रूते तस्मिन् विषये कथयति भगवान् भाष्यकारः, अस्तु तर्हि समुदाय संज्ञा भवति। ननु चोक्तं समुदाय संयोगादिलूपो मत्स्ये इति, अर्थात् मत्स्ये इत्यत्र दोषः स्यात्, यथा पूर्वं सः दोषः उक्तः तदा उच्यते नैष दोषः। वक्षत्येतद् अन्त्यात् पूर्वः मस्येर्मिद अनुषंग संयोगादि लोपार्थम्। अग्रे तत्र एतद् वार्तिकं भवति, तो मस्येः अन्त्यात् पूर्वः मित् अनुषंग संयोगादि लोपार्थम् वर्तते। अर्थात् तत्र अन्त्यात् अचः परे यह नुम् भवति, तो नुमि सत्यपि अनुपधत्वात् अत्र न लोपः न भविष्यति, किन्तु संयोगादि लोपः तस्य भविष्यति। अर्थात् तत्र सकारस्य जकारस्य तत्र लोपः भविष्यति, नकारस्य लोपः न भविष्यति, यतोहि तत्र उपधायां न वर्तते। इत्येवं समाधानं तत्र भाष्यकारेण विहितम् अनेन वार्तिकमाध्यमेन इत्थं तत्र प्रतिपादयति। अग्रे कथयति अथवा अविशेषेण संयोग संज्ञा विज्ञायते। तात्पर्यम् अविशेषण इत्यस्य किं तात्पर्यम्? अविशेषण तत्र तत्र यथा प्रयोगः भवति, प्रयोगानुसारेणमेव व्याख्यानं भवति। अतएव तत्र उच्यते अविशेषेण संयोग संज्ञा विज्ञायते, द्वयोरपि बहुनामपि। तत्र द्वयोर्या संयोग संज्ञा तदाश्रयः लोपः भविष्यति, इसको संयोगादिरन्ते च इति सूत्रेण, अतः अत्र दोषः न भवति। यद्यप्युच्यते निर्ग्लायात् निर्मलायात् निर्ग्लेयात् निर्मिलयत् वान्य संयोग इत्येवं न प्राप्नोति। अत्र किं स्यात्? अत्रोच्यते अंगेन संयोगादि विशेषयिष्यामः, अर्थात् संयोगादि यदंगम, संयोगादि यदंगम। तो अंगेति कृत स्वीकारेण तत्र ग्लय इत्येव अंगम स्यात्, मलय इत्येव अंगम स्यात्, न तु निर्ग्लय इति निर्मलय इति। अतः अत्र वान्य संयोगादि सूत्रेण अत्र इत्थं भवितुमर्हति। एवं तावत् सर्वम् अंगं परिहृतम् इति समाहितम्। अत्र गोमान करोति यौमान करोति कथयति संयोगान्तस्य लोप इति लोपः न प्राप्नोति, तस्य प्राप्तिरेव भवति। कथम्? अत्र संयोगान्तत्वं नकारे न आगच्छति, अतः तस्य लोपः न भवति। कथं न भविष्यति? पदेन संयोगान्तं विशेषयिष्यामः, अर्थात् संयोगान्तं यत् पदं तस्य लोपः भवति। अत्र संयोगान्तं पदमेव नास्ति, अस्माद् हेतु अत्र नकारस्य लोपः न भवति, तत्र कश्चन दोषः न भवति। तत्र अग्रे प्रयोगः यः वर्तते निर्ग्लानः निर्मालः। अत्र कथं स्यात्? तो संयोगादेराते धातुर्यण्वता इति निष्ठा नकारस्य तत्र नत्वं कथं स्यात्? अत्रापि उच्यते धातुना संयोगादि विशेषयिष्यामः। संयोगादि यः धातु तत्र यण्वान्, तस्मात् परस्य निष्ठा तकारस्य नकारः भवति एवं उच्यते, तर्हि अत्रापि दोषः न भवति। इत्थं भाष्यकारेण अत्र समाहितं यत् बहुपक्षे बहुनां पक्षेपि दोषः नास्ति, द्वयोः पक्षेपि दोषः नास्ति। तो यथा प्रयोगं तत्र द्वयोरपि व्याख्यानद्वयमपि कर्तुं शक्यते, किन्तु सिद्धान्ततः द्वयोरेव असंयोग संज्ञा भवति इत्येव तत्र विचारः समीचीनः वर्तते। अयं यः विचारः अत्र आगतः, अथवा विशेष संज्ञा विज्ञाते द्वयोर्द्वयोः तत्र
एतद् भाष्यम् एकदेशी भाष्यं वर्तते, यतोहि अत्र विभिन्नरूपेण भिन्नतया व्याख्यानं करणीयं जायते। तो व्याख्यानस्य तथा आश्रयणात् तद् व्याख्यानमेव गौरवग्रस्तं वर्तते इति कृत्वा एतत् समाधानं भगवता भाष्यकारेण यत् कृतं वर्तते तत् सिद्धान्तपक्षतः नास्ति, अपितु एकदेशीपक्षतः वर्तते इति निश्चीयते। एवमेव तत्र ये टीकाकाराः तेपि समाहितवन्तः सन्ति। अपरः तत्र विचारः कश्चन आगच्छति। अत्र स्वरानन्तरहितवचनं स्वरैः अनन्तरहिताः संयोगसंज्ञा भवन्ति इति वक्तव्यम्। अर्थात् एतत् वचनम् अत्र पृथक्, यतोहि अत्र हलोनन्तराः संयोगः इति लिखितं वर्तते। तर्हि अनन्तरहितत्वं कैः भाव्यम् इति एतस्य कथनं नास्ति। अतः अत्र स्वरैरन्तरहिताः हलः संयोगसंज्ञाः भवन्ति इति एव रूपेण तत्र व्याख्यानं करणीयं। तत्र प्रश्नः भवति किं प्रयोजनं? तत्र उत्तरति भाष्यकारः व्यवहितानां मा भूत्। यत्र अकारस्य व्यवधानः वर्तते तत्र तेषां संयोगसंज्ञा न भवति। यथा पचति पनसम्, अत्र पचति इत्यत्र प च अनयोः मध्ये तत्र अकारः तिष्ठति, तस्य अकारस्य सत्वात् अत्र संयोगसंज्ञा न जायते। एवमेव पनसम् इत्यत्रापि बोध्यम्। अत्र एतस्मिन् विषये पुनः कथ्यते, भाष्यकारः तत्र आक्षेपस्य उपरि आक्षेपं विदधाति। ननु च अनन्तरः इत्युच्यते तेन व्यवहितानां न भविष्यति। अनन्तरः इति कथनं वर्तते? हलः अनन्तराः हलः संयोगसंज्ञाः स्युः इति कथितं वर्तते। तेन यदा यत्र अनन्तराः हलः न सन्ति व्यवहिताः सन्ति तत्र स्वयमेव न भविष्यति। अत्र स्वरानन्तरहित वचनम् इति कथनस्य का आवश्यकता? तदा उच्यते इष्टम् आनन्तर्यं व्यवहितेऽपि, अर्थात् व्यवहितोऽपि अनन्तर शब्दः दृश्यते। तात्पर्यं किमस्ति? यत् शास्त्रस्य प्रमाणत्वेन सत्त्वेऽपि तत्र लोके कीदृशः व्यवहारः भवति, सः व्यवहारः शास्त्रेऽपि तावत् गृह्यते। एवं तत्र दृश्यते व्यवहितेऽपि अनन्तरशब्दस्य प्रयोगः लोके दृश्यते। यथा उच्यते अनन्तरौ इमौ ग्रामौ इत्युच्यते। तयोश्चैव अन्तरा नद्यस्य पर्वताश्च भवन्ति। एवं दृश्यते यथा तत्र ग्रामद्वयम् अत्यंत समीपवर्ती भवति, तथापि मध्ये किंचित तत्र व्यवधानं जायते एव, यतोहि सीमांकनं सर्वत्रापि भवति। तो सीमांकन विषये क्वचित पर्वताः गृह्यन्ते, क्वचित नद्याः गृह्यन्ते, क्वचित् च तत्र किमपि तत्र चिह्न विशेषः कश्चन गृह्यते। तथा तत्रापि तस्य चिह्न विशेषस्य पर्वतस्य नद्यः व्यवधानस्य सत्वादपि अनन्तरौ इमौ ग्रामौ इति प्रयोगः दृश्यते। तेन ज्ञायते तत्र अनन्तरौ अपि तत्र व्यवहितेऽपि अनन्तर शब्दस्य प्रयोगः भवति। तत्र प्रश्नः भवति यदा व्यवहितेऽपि अनन्तर शब्दस्य प्रयोगः जायते अनन्तर शब्दस्य, तर्हि व्यवहितेऽपि अनन्तर शब्दः भवति। अनन्तर्य वचनम् इदानीं किमर्थं स्यात्? यदा व्यवहितेऽपि अनन्तर शब्दस्य प्रयोगः जायते तर्हि अनन्तर्य वचनं हलोनन्तराः संयोगः इति सूत्रे कथं वर्तते? किं तत्र तस्य किं प्रयोजनं वर्तते? एतत् समाधानं वार्तिककारः वदति। अनन्तर्य वचनं किमर्थम् इति चेत् एकप्रतिषेधः। अनन्तर्य वचनम् इत्थं भवति यत् एकस्य संयोग संज्ञा न भवेत्। यतः अनन्तर कथनेन न्यूनतया तत्र द्वौ हलौ भाव्यौ, तदैव तत्र अनन्तर्यस्य विचारः भविष्यति। यतोहि एकस्य विषये अन्तरशब्दस्य प्रयोगः न दृश्यते।
एतस्य वार्तिकस्य व्याख्यानं भाष्यकारः कथयति एकस्य हलः संयोग संज्ञा मा भूत् किंच स्यात् यद् एकस्य हलः संयोग संज्ञा स्यात् येषु उभयोष इजादेषु गुरुमतो निश्चय इति आम प्रसिद्ध्येत् यतो अत्र इ तत्र एकः वर्तते तत्र एवमेव उ इत्यत्र एकः भवति अत्रापि तत्र आम इत्यस्य प्रसक्तिः स्यात् इजादित्वमादाय इजादि तत्र गुरुमाना इजादेश गुरुमतनिष्ठा इति सूत्रेण तदा उच्यते नवा अतज्जातीय व्यवायात् उच्यते नवा एष दोषः किं कारणं तत्र अतज्जातीयस्य व्यवायात् अर्थात भिन्न जातीयस्यैव व्यवधानं भवति तत्र स्वजातीयस्य व्यवधानं न भवति तो अतज्जातीयकं हि लोके व्यवधायकं भवति यथा तत्र पशूनां मध्ये कश्चन मनुष्यः गच्छति मनुष्यः स तत्र व्यवधानत्वेन तिष्ठति तो पशूनां समुदायः इति वक्तुं न शक्यते तस्य पुरुषस्य तत्र सत्त्वात् एवमेव तत् यतो भिन्न जातीयकं जातीयः सः वर्तते तो अतएव अतज्जातीयकं हि लोके व्यवधायकं भवति प्रश्नः भवति कथं पुनर्ज्ञायते अतज्जातीयकं लोके व्यवधायकं भवति एतस्य तात्पर्यम् इत्थं वर्तते यत् भिन्न जातीयस्य व्यवधान विषये कश्चन लोक विचारः अथवा लोक व्यवहारः उदाहरणं वा किञ्चित् वर्तते वा न वा वर्तते इति तत्र इति धिया अत्र आक्षेपः वर्तते तदा कथ्यते एवं च कश्चित् पृच्छति अनन्तरे एते ब्राह्मणकुले तत्र अनन्तरे एते ब्राह्मणकुले इति कञ्चित् पृच्छति स कथयति नानन्तरे वृषलकुलम् अनयोः अन्तरः एतयोः ब्राह्मणकुलयोः मध्ये कश्चन वृषलकुलं वर्तते अतः तस्य व्यवधानसत्त्वात् इति न वक्तुं शक्यते अतः तत्र भिन्न जातीयकं व्यवधानं भवति इति वक्तुं शक्यते किं पुनः कारणं क्वचित् अतज्जातीयकं व्यवधायकं भवति क्वचित् न अर्थात् तत्र उदाहरणद्वयम् अस्माभिः लभ्यते एकम् उदाहरणं तत्र भिन्न जातीयस्यापि सत्त्वात् अनन्तरौ इमौ ग्रामौ इति व्यवहारः दृश्यते लोके तत्र नद्यः एवं तत्र पर्वतादीनां सत्त्वेपि अनन्तरौ इमौ ग्रामौ इति व्यवहारः दृश्यते अत्र तु भवान् कथयति यत् अनन्तरे एते ब्राह्मणकुले स आह नान्तरे वृषलकुलम् अनयोः अन्तरः तो एवं भिन्नं भिन्नं स्वरूपं कथं दृश्यते लोके व्यवहारत्वेन किं पुनः कारणं क्वचित् अतज्जातीयकं व्यवधानं न भवति क्वचित् न भाष्यकारः समाधाति एवं नास्ति सर्वत्रैव हि अतज्जातीयकं व्यवधायकं भिन्न जातीयकस्य व्यवधानं सर्वत्रैव भवति अनन्तरौ इमौ ग्रामौ इत्यत्रापि वर्तते अनन्तरे ब्राह्मणकुले अत्रापि वर्तते कथं तर्हि तत्र ग्रामविषये तु एवं नास्ति अत्र ब्राह्मणकुलविषये कथं वर्तते अत्र उच्यते पूर्वं ग्राम शब्दस्य अर्थः कः इति तावत् विचारणीयः ग्राम शब्दस्य शब्दः अयं बहुवर्थः एकः तत्र ग्राम शब्दार्थः भवति शाला समुदायो ग्रामः अस्त्येव तत्र शाला समुदाय वर्तते यथा ग्रामो दग्धः एवं रूपेण तत्र विचारः भवति यद्यपि सर्वस्य ग्रामस्य दहनं न भवति केषाञ्चित् ग्रहाणां दहनं भवति तथापि दग्धोऽयं ग्रामः इति व्यवहारः दृश्यते अस्ति वाट परिक्षेपे वर्तते तत्र यः मार्गः भवति तत्र मार्ग विषयेपि तादृशः प्रयोगः यथा ग्रामस्य तत्र या मर्यादा भवति अस्मात् स्थानात्
अयं ग्रामः आरभ्यते। तो तत्तां मर्यादां यदा तत्र अग्रे तत्र तत्र तां मर्यादां तत्र तस्य लङ्घनं कृत्वा यदा अग्रे गच्छति सः तत्र यः तत्र पथिकः सः कथयति ग्रामं प्रविष्टः, ग्रामं प्राप्तः एवं रूपेण या ग्रामे प्रवेशः अस्माकं जातः एवं रूपेण। तो एवं तत्र बाटपरिक्षेपे भी ग्राम शब्दस्य प्रयोगः वर्तते, मनुष्यविषयेपि वर्तते। यदा तत्र यदा निमन्त्रणादिकं भवति बहूनां ग्राम्यजनानां ततः सर्वे न गन्तुमर्हन्ति, तत्र एकस्मात् कुलात् कश्चन एकः गच्छति इति अधुनापि काचन एवं परिपाटी दृश्यते तत्र लोकव्यवहारे। तस्य ग्रामस्य यः जनः आगतः न उच्यते सः ग्रामः आगतः, सम्पूर्णः ग्रामः न आगच्छति, कश्चन एकः जनः आगच्छति तदापि सः ग्रामः आगतः एवं प्रयोगः भवति, सः ग्रामः गतः इति एवं रूपेण प्रयोगः भवति। तेन केवलं मनुष्ये तादृशः व्यवहारः वर्तते। अधुनापि तत्र क्रीडा विषये दृश्यते, यदा तत्र क्रीडा भवति तर्हि एकस्य देशस्य कश्चन तत्र कश्चन दलविशेषः गच्छति, तस्य दलविशेषस्य यदा जयः भवति तदा उच्यते सः देशः तत्र जयं लब्धवान्, यश्च पराजितः भवति सः देशः तत्र पराभवं लब्धवान्। एवं रूपेण यद्यपि सः देशः जितः पराजितो वा एतादृशः व्यवहारः तत्र शोभनः नास्ति, यतोहि केवलं तत्र केचन दलसदस्याः एव जिताः पराजिताः वा भवन्ति, तथापि तादृशः व्यवहारः दृश्यते। एवं तत्र मनुष्येपि तादृशः व्यवहारः भवति। एवं सारण्यके समीपके सस्थण्डलिकेपि ग्राम शब्दस्य व्यवहारः दृश्यते। अर्थात् यथा पूर्वस्माभिः उक्तं यत् कस्यचित् सर्वेषामपि ग्रामाणां काचन तत्र मर्यादा भवति, तत्र कश्चन सीमा भवति, तं सीमानम् उल्लङ्घ्य यदा अग्रे गच्छति तदा ग्रामे प्रविष्टः एवं रूपेण व्यवहारः दृश्यते। तो तत्र तादृशं यत् आरण्य विशिष्टः, तादृश सीम विशिष्टः, तादृश स्थण्डिल विशिष्टः यः शाला समुदायः सः ग्राम पदेन गृह्यते। अतएव तत्र यदा सीम्नि प्रदेशे तत्र प्रवेशः अस्माकं भवति ग्रामो लब्धः एवं रूपेण व्यवहारः दृश्यते। ततः सारण्यके ससीमके सस्थण्डलिके वर्तते तम अभिसमीक्ष एतत् प्रयुज्यते अनन्तरौ इमौ ग्रामौ। तो अत्र यदा तत्र द्वयोः ग्रामयोः मध्ये यत् सीम प्रदेशः वर्तते तयोर्मध्ये कश्चन व्यवधान विशेषः नास्ति, अतएव तादृशः व्यवहारः वर्तते। अतएव अनन्तरो ग्रामो व्यवहारः सर्वत्रैव हि अतज्जातीकं व्यवधायकं भवति। फलतः अत्र भिन्नतया यत् तत्र प्रश्नः यः उत्थापितः स्वरानन्तरहितवचनम् एतत् पृथक् वचनं करणीयं, स्वरयनन्तरिताः संयोगसंज्ञा भवन्ति, एतस्य वचनस्य आवश्यकता कथनस्य नास्ति। फलोऽनन्तराः संयोगः इति सूत्रे यः अत्र अनन्तरः इति पदं वर्तते तत्र अनन्तरपदस्य सत्वात् तस्य अर्थस्य स्वयमेव प्राप्तिर्जायते। यत् विजातीयस्य व्यवधानं भवति सजातीयस्य व्यवधानं न भवति। यत्र केवलं हलां समुदायः वर्तते तत्र द्वयोः हलोः संयोग संज्ञा भवति। यत्र द्वौ एव हलौ वर्तेते तत्र तयोः संयोग संज्ञा भवति।
एवं रूपेण यत्र त्रयः सन्ति तत्रापि द्वयोः यदा शुद्ध्युपास्य इत्यत्र सुदधय इत्यवस्यां दध इत्यनयोः संयोग संज्ञा भवति दय इति अनयोः संयोग संज्ञा भवति दध इति सम्पूर्ण समुदाय संयोग संज्ञा न भवति एतादृशः विचारः भाष्यकारस्य सिद्ध्यति यद्यपि एकदेशी पक्षतः दधय इति समुदायस्यापि संयोग संज्ञा भवितुमर्हति अयमपि पक्षः तत्र स्वीकृतः वर्तते किन्तु तस्य विषये यद् व्याख्यानं दत्तं तस्य व्याख्यानस्य गुरुत्वात् स तद्व्याख्यानं तत्र सिद्धांत व्याख्यानं न स्वीक्रियते एवं सर्वैः टीकाकारैः तथा व्याख्यातं वर्तते। तो इत्थं हलोनन्तरः संयोगः इति सूत्र विषये तत्र यः विचारः सञ्जातः तत्र विषये के विचारः अस्माभिः तत्र कृताः सन्ति एतस्य सूत्रस्य व्याख्यान विषये पूर्वम् अनन्तरः इत्य विषये तत्र विचारः भवति। अनन्तरः इत्यत्र कः समासः पुनः तत्र अनयोः विग्रहयोः कः विग्रहः तत्र स्वीकरणीयः इत्यत्र विचारः सञ्जातः तत्र एकं पक्षमादाय तत्र दोषः दत्ताः तेषां समाधानमपि विहितम् अनन्तरं भगवता भाष्यकारेण तत्र समाहितं यत्र द्वयोः संयोग संज्ञा भवति नति बहुनां सत्स्वेत् बहुषु सत्स्वपि तत्र द्वयोः संयोग संज्ञा इति तत्र भगवता भाष्यकारेण समाहितम् अस्तु तर्हि द्वयोः संयोगः एवं रूपेण तत्र इन्दि द्विईषति इत्यत्रपि दोषः दत्तः वर्तते तस्य समाधानमपि भगवता भाष्यकारेण विहितम्। अनन्तरं तत्र एकदेश यद् व्याख्यानं वर्तते तद् व्याख्यानं कथं तत्र उचितं न भवति इति अस्माभिः तत्र भाष्यदृष्ट्या व्याख्यातम्। अत्र अपरं सूत्रं वर्तते मुखनासिका वचनोनुनासिकः इति सूत्रमस्ति। मुख सहित नासिकोच्चार्यमाणो वर्णो नासिक संज्ञा स्यात् इति तत्र वर्तते व्याख्यानम्। अत्र मुखनासिका वचनः इति शब्दः वर्तते। एतस्य किं तात्पर्यम् कथम् एतत् पदं सिद्ध्यति यतोहि मुख शब्दः नासिका शब्दः वर्तते। तो अत्र मुख नासिका अत्र समासः कः वर्तते पुनः वचन शब्देन कीदृशः समासः कथं तत्र मुखनासिका वचन इति शब्दः सिद्धिर्भवति इति विषये भगवान् भाष्यकारः तत्र विचारयति। अत्र मुख शब्दः तत्र प्राणिङ्गवाची वर्तते नासिका शब्दो प्राणिङ्गवाची वर्तते। तो प्राणिङ्गत्वात् अत्र मुखं च नासिका च इति मुखनासिकम् अत्र एकवद्भावः स्यात् समाहारद्वन्द्वः स्यात् नपुंसकं स्यात् मुखनासिकम् इति स्यात्। अवचनम् इति कथनस्य तत्र यदा तत्र अवचनम् इत्यत्र नये समासः श्रीयते तर्हि तस्य संगतिः न भवितुमर्हति। फलतः एतद् यत् सर्वं कथनं वर्तते तत् तत्र तर्कदृष्ट्या उचितं न प्रतीयते। अतः एतस्य किं व्याख्यानम् इति भगवता भाष्यकारेण एतत् सर्वं बोधयितुं तत्र अयम् आक्षेपः विहितः वर्तते। भाष्यकारः समाददाति मुखं च नासिका च मुखनासिकं मुखनासिकं वचनम् अस्य सोऽयं मुखनासिका वचनम्। अर्थात मुखम च नासिका च मुखनासिकम् अत्र तु प्राणिङ्गत्वात् एकवद्भावात् अर्थात् एकवद्भावानां तत्र समाहारद्वन्द्वः तेन समाहारद्वन्द्वसात् तत्र मुखनासिकम् इति भवति। मुखनासिकं वचनम् अस्य सोऽयं मुखनासिका वचनम् एवं रूपेण बहुव्रीहि समासः जायते। किन्तु अत्र विचारः भवति तत्र मुखनासिकं वचनम् अस्य यदा एवं भूतः विग्रहः क्रियते तर्हि समासे सति मुखनासिक वचनः इति स्यात्। मुखनासिका वचनः इति कथं भवितुमर्हति यद्येवं मुखनासिक वचनः इति प्राप्नोति उच्यते निपातनात् दीर्घत्वं भविष्यति। अतः निपातनात् दीर्घत्वं कथं भविष्यति अर्थात् अत्र
यतो हि तादृशः प्रयोगः भगवता पाणिनिना कृतः वर्तते, किमपि सूत्रं तत्र दीर्घविधायकं नास्ति, प्रयोग सामर्थ्यात् निपातनात् तद्दीर्घः भवति इति उच्यते। किन्तु एतत् कथनमपि उचितं न प्रतीयते। यतो हि निपातन कल्पनं तत्र क्रियते यदा किमपि अन्यत् तत्र समाधानं न भवति। अतः अत्र किञ्चित् समाधानं तत्र कर्तुं शक्यते। फलतः अत्र एतद् व्याख्यानम् उचितं नास्ति, निपातनात् तत्र दीर्घविधानरूपम्। अतएव अत्र अथवा इति कथनं वर्तते, अथवा मुखनासिकम् आवचनम् अस्य सोऽयं मुखनासिकावचनः। अत्र आङ् उपसर्गक वच धातुः ल्युट् प्रत्यये कृते सति आवचनम् इति तत्र शब्दः स्वीक्रियते। प्रश्नः भवति, वचनम् इत्यनेन तत्र सर्वं सिद्ध्यति, अत्र आवचनम् इत्यस्य किं तात्पर्यं, किमिदम् आवचनम् इति? भगवान् भाष्यकारः अत्र समाददाति, ईषदर्थे क्रियायोगे मर्यादा विधौ च यत् एतमातं गीतं विद्याद्वाक्य स्मरणयो रंगित इति विषये तत्र आशब्दः ईषदर्थेऽपि कथितः वर्तते। अतः अत्र आशब्दः ईषदर्थवाचकः वर्तते। आ ईषद् वचनम् इति आवचनम् एवं रूपेण अत्र कर्मधारय समासः। किंचित् तेन किम् आगतम्, ईषद् वचनम् आवचनम् इत्यस्य किं तात्पर्यं? किंचित् मुखवचनं, किंचित् नासिकावचनम् इत्यर्थः। अर्थात् केचन शब्दाः मुखेन उच्चार्यन्ते, अर्थात् ताल्वादि स्थानैः उच्चार्यन्ते, केचित् नासिका उच्चार्यन्ते। अतः किंचित् मुखवचनं, किंचित् नासिकावचनम्, अर्थात् तस्य उच्चारणे तत्र ईषत् तत्र योगदानं ताल्वादि स्थानानां भवति, ईषत् योगः तत्र नासिकायाः भवति इति कृत्वा किंचित् मुखवचनं किंचित् नासिकावचनम् इत्युच्यते। एवं रूपेण समाधानम् अत्र कथितः वर्तते। तो अत्र भागस्य मुखेन उच्चारणं, भागस्य नासिका एवं रूपेण, अर्थात् तत्र यः समुदायः भवति अनुनासिकः शब्दवर्णः, तस्य तत्र तस्य अर्धभागः मुखेन उच्चार्यते, अर्धभागः नासिकायाः वा, एवं रूपेण अपि तादृशं समाधानं वक्तुं शक्यते। भाष्यकारः कथयति एतदपि समाधानम् उचितं न प्रतीयते। यतो हि अत्र सर्वेषामपि वर्णानां तत्र कण्ठादिस्थानैरेव भवति, नासिकाया तु कस्यापि न भवति। कथम् एतत् सुलभं स्यात्? नासिकायापि योगदानम् उच्चारणे भवति इति कृत्वा मुख द्वितीया वा नासिका वचनं सोऽयं मुखनासिका वचनः, अर्थात् मुख द्वितीया नासिका इति मुखनासिका, मुखनासिका वचनम् अस्य सोऽयं मुखनासिका वचनः एवं रूपेण समाधानम् अत्र दत्तं वर्तते। अत्र मुख द्वितीया नासिका इति कर्मधारय समासः, अथ च मध्यम पदलोपी समासः। मुख द्वितीया नाम मुख सहाया नासिका एवं रूपेण एतत् व्याख्यानम् एतस्य विहितम्। अनन्तरमपि तादृशं व्याख्यानं वर्तते, मुखोपसंहिता वा नासिका इति मुखनासिका उपसंहिता। एवं तत्र उपसंहिता नाम समीपवर्ती, नासिका अपि वचनम् उच्चारणस्थानं यस्य स्वयं मुखनासिका वचनः। एवं तत्रापि समाधानं दत्तं। सामान्यतया अत्र मुख द्वितीया नासिका मुखनासिका, मुखनासिका वचनम् अस्य इति मुखनासिका वचनः इति अयं यः विग्रहः समासो वा वर्तते, तद्रीत्या एव अत्र समाधानं भगवता भाष्यकारेण यथा विहितं तदेव सिद्धान्ति भवति। उपोपसंहिता वा नासिका वचनं स्वयं मुखनासिका इत्यपि यद्यपि स्वीक्रियते, तथापि तत्र मुखद्वितीया नासिका इति रूपेण तत्र ये व्याख्याकाराः ते सम्यक्तया तथैव स्वीकृतवन्तः सन्ति। एवम् अत्रापि मुखनासिका वचनः इत्यस्य शब्दस्य समासविषयचिन्तनं तद्भगवता भाष्यकारेण सम्यक्तया प्रतिपादितम्। अधुना तत्र मुखग्रहण विषये चिन्तनं वर्तते। अथ मुखग्रहणं किमर्थम्?
नासिका वचनोनुनासिका इत्येव सूत्रं स्यात्। तत्र मुखग्रहणस्य आवश्यकता एव नास्ति। तदा उच्यते नासिका वचनोनुनासिका इत्युच्यमाने यमानुस्वाराणाम् एव प्रसज्येत् मुखग्रहणे पुनः क्रियमाणे न दोषः भवति। यतोहि अनुस्वार यमानां च नासिका स्थानमिष्यते। अनुस्वार यमानां च नासिका स्थानमुच्यते इति कथनं वर्तते। तेन नासिका स्थानं केवलं यमानाम् अथ च अनुस्वाराणाम् एव स्यात्। तेन तेषामेव अनुनासिक संज्ञा स्यात्, अन्येषां न स्यात्। मुखग्रहणं यदा क्रियते यत्र येषां मुखेनापि उच्चारणं भवति अथ च तत्र नासिकापि उच्चारणं भवति। यथा ङ यण न म एते तत्र शब्दाः सन्ति हलवर्णेषु। अच वर्णेषु सर्वेपि एवं भूताः वर्णाः येषां नासिकया उच्चारणं भवति, मुखेनापि उच्चारणं भवति। अतएव अत्र एवं वर्तते यत्र व्यञ्जनेषु तत्र ङ यण न म एते नित्यानुनासिकाः सन्ति। तत्र यावाला इति अनित्याः अनुनासिकाः सन्ति। एवं अजवर्णाः सर्वेपि अनित्याः अनुनासिकाः भवन्ति। कदाचित् अनानुनासिकाः भवन्ति, कदाचित् अनुनासिकाः भवन्ति। एवं तत्र समाधानं वर्तते। तो यमानाम् अनुस्वाराणामेव अनुनासिक संज्ञा न स्यात्। अन्येषामपि ङ यणाम इति हलवर्णानां यावलानाम् अथ च सर्वेषाम् अचाम् एतेषामपि अनुनासिकत्वं स्यात्। एतदर्थम् एतत् कथनं वर्तते। पुनः तत्र शंका भवति अथ नासिका ग्रहणं किमर्थम्? मुखवचनो नासिका इत्येव सूत्रं स्यात्। तदा उच्यते यदा एवं स्यात् तर्हि क च त ट प एतेषां सर्वेषाम् अनुनासिक संज्ञा स्यात्। नासिका ग्रहणे तु एतेषां तत्र अनुनासिक संज्ञा न भवति। एवं तत्र विचारः सञ्जातः। अधुना तत्र भाष्यकारः मुखग्रहणस्य प्रत्याख्यानं विदधाति यत् मुखग्रहणं तत्र आवश्यकं नास्ति इत्यर्थः। कथं नास्ति? तत्र मुखग्रहणं शक्यम् अकर्तुं केन इदानीं उभयवचनानां भविष्यति। अर्थात् येषां तत्र मुखेनापि उच्चारणं वर्तते अथ च नासिकया उच्चारणं वर्तते तेषां ग्रहणं कथं स्यात्? तदा तत्र लोकव्यवहारं प्रदर्शयन्ति प्रसादवासिन्यायेन। तद्यथा केचित् प्रसादवासिनः, केचित् भूमिवासिनः, केचित् उभयवासिनः। प्रासाद इत्युक्ते तत्र अट्टालिकायां ये वसन्ति ते प्रासादवासिनः भवन्ति। ये च तत्र भूतलवासिनः भवन्ति ते भूमिवासिनः भवन्ति। केचन एवं भूताः भवन्ति तेषां किञ्चित् स्थानं तत्र भूतलेपि वर्तते, तत्र प्रथमतलेपि केषाञ्चित् अट्टालिकायामपि वर्तते, ते उभयवासिनः भवन्ति। तो ये प्रासादवासिनः गृह्यन्ते तेषां ये प्रासादवासिनः गृह्यन्ते ते प्रसादवासी ग्रहणेन। ये च भूमिवासिनः गृह्यन्ते ते भूमिवासी ग्रहणेन। ये उभयवासिनः गृह्यन्ते एव ते प्रसादवासी ग्रहणेन भूवासी ग्रहणेन। तात्पर्यं किम्? अर्थात् तत्र एवं भूताः वर्णाः सन्ति। ये केचन नित्याः अनुनासिकाः सन्ति, केचन तत्र अनित्याः तत्र नित्याः अननुनासिकाः सन्ति, केचन च अनित्याः अनुनासिकाः। यथा क च त ट प ग ज द ड भ घ झ ध तत्र एवं रूपेण तत्र क च त ट भ ख छ ठ थ फ ग ज द ड भ घ झ ढ ध फ एते सर्वेपि वर्णाः नित्याः अननुनासिकाः सन्ति। एवं हकारोऽपि तादृशः वर्तते, रकारोऽपि तादृशः वर्तते। एते सर्वेपि वर्णाः तत्र नित्याः तत्र अननुनासिकाः वर्णाः। एवमेव तत्र ङ यण नम यमाः अनुस्वारः एते नित्याः तत्र नासिकावचनाः अर्थात् अनुनासिकाः सन्ति। किन्तु यावाला एते वर्णाः ये सन्ति सर्वेपि ये अजवर्णाः सन्ति ते
तत्र अनुनासिकाः अपि भवन्ति, अननुनासिकाः भवन्ति। तेषां तत्र नासिकाग्रहणेनापि ग्रहणं भवितुमर्हति, मुखग्रहणेनापि तेषां ग्रहणं भवति। तो नासिका वचनः अनुनासिका इत्युच्यमाने तेषाम् अर्थात् येषां केवलं नासिकया उच्चारणं भवति, नियमानुसाराणां तेषामपि ग्रहणं भविष्यति। ये नित्याः अनुनासिकाः निगणया नाम तेषामपि ग्रहणं भविष्यति। एवं तत्र ये तत्र उभयवचनाः अर्थात् ये नित्या अनित्याः अनुनासिकाः सन्ति तेषामपि ग्रहणं भविष्यति। अतः मुखग्रहणस्य आवश्यकता एतस्मिन् सूत्रे नास्ति एवं उच्यते। एवं ह्यापि केचित् मुखवचनाः, केचित् नासिकावचनाः, केचित् उभयवचनाः। तत्र ये मुखवचनाः तेषां नासिकाग्रहणेन, ये तत्र ये मुखवचनाः गृह्यन्ते ते मुखग्रहणेन, ये नासिकावचनाः गृह्यन्ते ते नासिकाग्रहणेन, ये उभयवचनाः गृह्यन्ते एव ते मुखग्रहणेन नासिकाग्रहणेन च। इत्थं प्रसादवासिन्यायेनैव एतेषां सर्वेषां ग्रहणं स्यात्, अन्येषां न स्यात्। अत्र तत्र आक्षेपः कश्चन भवति, भवेत् उभयवचनानां सिद्धं यमानुस्वाराणामपि प्राप्नोति, अर्थात् यमानुस्वाराः ये सन्ति तेषाम् नासिक संज्ञा स्यात्। तदा उच्यते भवतु नाम एतेषां नासिक संज्ञा। तर्हि अनुनासिकाम् आदाय यत् कार्यं तद् भवेत्। तदा उच्यते नैव दोषो न प्रयोजनम्। एवं भूतं किमपि उदाहरणमेव नास्ति लोके यत्र एतान् आदाय तत्र अनुनासिक कार्यस्य विधानं तत्र स्यात्, अर्थात् अनुनासिकोद्देश्यकं कार्यमत्र स्यात्। तत्र एकः प्रश्नः अपरः अपि भवति, इतरेतराश्रयं तु भवति, अर्थात् अनुनाश्रय दोषः भवति। उच्यते क इतरेतराश्रयता, सतः अनुनासिकस्य संज्ञया भवितव्यं, संज्ञया च नाम अनुनासिकः भाव्यते, तदितरेतराश्रयं भवति। अर्थात् यदा ये अनुनासिकाः भवन्ति, गयणा नाम अन्य सर्वे अचः यावाल इत्यादयः, यदा एते अनुनासिकाः भवन्ति तदा एतेषाम् अनुनासिक संज्ञा भवति। अथ च यदा एतेषाम् अनुनासिक संज्ञा स्यात् तदैव अनुनासिकत्वेन एतेषां व्यवहारः स्यात्। तो अनुनासिकत्वे सति संज्ञया च तत्र अनुनासिकत्वम्। एवं रूपेण अत्र अन्योन्याश्रयः दोषः स्यात्। अन्योन्याश्रयाणि कार्याणि शास्त्राणि कार्याणि न प्रकल्पन्ते। अन्योन्याश्रय दोषग्रस्तानि यानि शास्त्राणि सन्ति तत्र स्वकीयानि कार्याणि न प्रकल्पते, एवं अत्र दोषः जायते। अत्र उच्यते अनुनासिक संज्ञायाम् इतरेतराश्रयोक्तम्। किमुक्तम्? सिद्धं तु नित्य शब्दत्वात्। नित्याः शब्दाः नित्येषु शब्देषु सतः अनुनासिकस्य संज्ञा क्रियते, न संज्ञा अनुनासिका भाव्यते। यदि तर्हि नित्याः शब्दाः किमर्थं शास्त्रम्? किमर्थं शास्त्रे चेत् निवर्तकत्वात् सिद्धम्। निवर्तकं शास्त्रम्। तात्पर्यं किमस्ति? अर्थात् शब्दाः नित्याः, ये शब्दाः तत्र अनुनासिक वर्णाः अनुनासिकाः सन्ति ते नित्याः अनुनासिकाः। ये तत्र नित्याः अननुनासिकाः तेपि नित्याः अनुनासिकाः सन्ति। ये च तत्र उभयाः सन्ति, अर्थात् अनुनासिकाः अपि सन्ति अनुनासिकाः अपि सन्ति, तो तेषां तादृशं स्वरूपम् उपदेशे एव विद्यते। यदा उपदेशे विद्यते तर्हि तेषाम् अनुनासिकत्वम् उपदेशे एव सिद्धं वर्तते, अनुनासिकत्वम् उपदेशे एव सिद्धं वर्तते। संज्ञया तेषाम् अनुनासिकत्वं न व्यवह्रियते। तत्र केवलं संज्ञया तादृशस्य व्यवहारस्य ज्ञानं क्रियते, एवमेव तादृशं स्वरूपं वर्तते। तो नित्याः शब्दाः नित्येषु शब्देषु सतः अनुनासिकस्य संज्ञा, अर्थात् तत्र अनुनासिकत्वं स्वयमेव विद्यमानं वर्तते, तस्य संज्ञा भवति। तत्र संज्ञया अनुनासिकानां तत्र विचारः न भवति, न संज्ञा अनुनासिका भाव्यते, एवं रूपेण विचारः। तदा शास्त्रं भवति यदा ते वर्णाः स्वयमेव अनुनासिकाः सन्ति तर्हि मुखनासिका वचनोनासिक शास्त्रस्य किं प्रयोजनं वर्तते? तदा वार्तिककारः कथयति किमर्थं शास्त्रं चेत् निवर्तकत्वात् सिद्धं। शास्त्रं निवर्तकं भवति। तत्र शास्त्रं निवर्तकं भवति। निवर्तकम् इत्यस्य किं तात्पर्यम्? निवर्तकम् इत्यस्य स्वरूपं भवति तत्स्वयमेव भाष्यकारः तत् स्पष्टं वदति।
आंग अस्मै अविशेषेण उपदिष्टः अननुनासिकः तत्र तत्सर्वत्र अनुनासिक बुद्धि प्रसक्ता तस्य अनेन निवृत्ति क्रियते छंदसि अचि परतः आंगः अननुनासिकस्य प्रसंगे अनुनासिक आंगोनुनासिकस्य छंदसि इति सूत्रं वर्तते। अत्र शास्त्रं तथा तस्य तादृशं व्यवहारं प्रतिपादयति इत्यर्थः। यथा आंग अस्मै अविशेषेण उपदिष्टा अनुनासिक उपदिष्टा वर्तते आंग तत्सर्वत्र अनुनासिक बुद्धि एव प्राप्तं भवति तस्य अनेन निवृत्तिः क्रियते अनेन शास्त्रेण किं तथा शास्त्रम् आंगोनुनासिकस्य छन्दसि इति शास्त्रं कीदृशी निवृत्तिः क्रियते छन्दसि अचि परतः छन्दसि वेदे अचि परतः यः आंग स अनुनासिकः यः भवति तस्य अनुनासिकस्य आंगः स्थान प्रसंगे तत्र अनुनासिकः आंग साधु भवति तो एवं शास्त्र निवर्तकं भवति तस्य बोधकं भवति व्यवहार संस्थापकं भवति इति शास्त्रस्य आवश्यकता वर्तते। अत्र कश्चन विचारः भवति यतोहि भाष्यकारः एव स्वयं कथयति मुग्ग्रहणं शक्यं कर्तुं तो अत्र मुखग्रहणस्य आवश्यकता नास्ति लोकव्यवहारेण तस्य सिद्धिः भवति अस्मात् हेतोः मुखग्रहणं किं व्यर्थं भवति वा यद्यपि अस्माकं पक्षः वर्तते यत् यथा तत्र अयुण् इति सूत्र तत्र वृद्धिरेज सूत्रस्य भाष्ये भगवता भाष्यकारेण यथा तत्र प्रतिपादितं वर्णेनाप्यनर्थकेन न भवितव्यं किम् इयता सूत्रेण तर्हि मुखग्रहणस्य प्रत्याख्यानं भवति तर्हि एकस्य पदस्य अत्र व्यर्थता सिद्ध्यति तेन किम् आयाति कीदृशस्य विचारः अत्र कर्तुं शक्यते वयम् अस्माभिः तत्र एवं वस्तु वर्तते यद्यपि तत्र प्रसादवासिन्यायेन एतत् समाधानं भवितुमर्हति मुखग्रहणस्य तादृशी आवश्यकता न वर्तते किन्तु भगवता भाष्यकारेण स्वयमेव अत्र उक्तं निवर्तकं शास्त्रम् तो शास्त्रेण तादृशः व्यवहारः स्थाप्यते अस्माद् हेतोः प्रसादवासिन्यायेन तादृशस्य समाधानस्य सत्त्वादपि तत्र शास्त्रेण तादृशस्वरूपस्य प्रदर्शनाय मुखग्रहणं तत्र सार्थकं भवति एवं वर्तते लोकव्यवहारेणापि तत्र एवं भूतानां प्रयोगाणां सिद्धिः व्यवहारस्य सिद्धिः भवितुमर्हति किन्तु शास्त्रं तस्य सर्वस्य कार्यस्य निवर्तकं भवति इति कृत्वा मुखग्रहणमपि तद्रीत्या तत्र उचितम् आवश्यकं च भवितुमर्हति एवं रूपेण किञ्चित् समाधानं वक्तुं शक्यते यतोहि अद्य समयः सञ्जातः एतस्य सम्पूर्णस्य सूत्रस्य व्याख्यानम् अत्र सम्पन्नम् अतः अत्रैव विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।